नर्तमपीहितं शुभमं वां सूर्यस्य यत्र विभुजन्त्यश्वानि यशसदा सगतस्थस्तदेकं देवानां श्रेष्ठं वपुषामवश्यम् तत्सुवां मित्रावरुणामहित्वमीर्मादस्तुषीरभिर्दुदुक्रे विश्वापिन्वधस्वतरस्य चेनामनो वामेकः पविरावावर्त अधारयदं पृथिवीमुदद्यां मित्रराजानावरुणामहोधिः वर्धय तमोषधे पिन्वदङ्गावदृष्टं रजतं सुभगदानो आभावस्वादस्त्रियजो वहन्तु यदरस्वयमुपायन् पर्वाग् घृतस्य जन्मगनो वर्तते वामुपसिन्धव प्रतिपक्षन्ति अनुश्रुता मम जिं वर्ध दुर्वीं बर्हिरिवयजुषा रक्षमाणा नमस्त्वन्ता दृढरक्षाधिकर्ते मित्रा सा देववरुणेणा स्वन्तः अत्रा विगत्ता सुकृते परस्पा इन्द्रा सा देववरुणेणा स्वन्तः राजानाक्षत्रमभिर्णीयमाना सहस्रस्थूनं विदृशः सहभौ हिरण्यरन्निगजो अस्य स्थूना विभ्राजते दिव्या अश्वजनीव भद्रे क्षेत्रे निमीता दिल्विलेवासने ममध्वो अधिगत्यस्य हिरण्यरूपमुषसो व्योष्ठावयस्थूनमुदीता सूर्यस्य आरोगतो वरुणमित्रकर्तमधश्चक्षाधे अदितिं दितिं च यद्वं हृष्टं नाधिविधे सुदानो अच्छिद्रं सर्व भुवनस्य गोपा तेन नो मित्रावरुणावदृष्टं दृढा सन्तो जिगीवान्तस्याम भद्रन्नो अपि वादयवनाः ओ हरिः ओम् ऋतस्योपावधिष्टदोरथम् सत्यधर्माणापरमे व्योमनि यमत्र मित्रावरुणावधो यमम् तस्मै वृष्टिर्मधो मत्पिन्वते दिवः सम्राजापस्य भुवनस्य राजथो मित्रावरुणा विदधे स्वदृशाः वृष्टिम् वाम् राधो अमृतत्वमीमहे द्या वा पृथिवी विचरन्ति तञ्जवाः सम्राजा उग्रावृषभा दिवस्पती पृथिव्या मित्रावरुणा विचर्षणि चित्रेभिरभ्रैरुपादिष्टथोरथम् याम् वर्षयथो असूरस्य मायया माया वाम् मित्रावरुणादिविश्रुता सूर्यो ज्योतिश्चरति चित्रमायूधम् तमभ्रेण वृष्ट्या गोहथो दिविपर्जन्यद्रप्सा मधुमन्दैरथे रथम् युञ्जते मरुदः शुभे सुखम् सूरो न मित्रावरुणागविष्टिषु रजांसि चित्रा विचरन्ति तञ्जवो दिवसम् राजापयसा न उक्षतम् वाचम् सुमित्रा वरुणा विरामतीम् पर्जन्यश्चित्राम् वदति कृषीमतीम् अभ्रावसतमरुदः सुमायजाद्याम् वर्षयतमरुणामारेपसम् धर्मानामित्रा वरुणा विपश्चिता प्रदरक्षेते असूरस्य मायजा ऋतेन विश्वम् भुवनम् विराजतः सूर्यमाधत्तो दिविचित्र्यम् रथम् वरुणम् वो रिषादसमृचा मित्रम् हवामहे परिव्रजेव बाह्वोर्जगन्वाम् सा स्वर्णरम् ता बाहवासुचेतुना प्रयन्तमस्मार्चते सेवम् गिजार्यम् महाविश्वासुक्षासुजोगुवे यन्नो नमस्याम् गतिम् मित्रस्य यायाम् पथा अस्य प्रियस्य सर्वण्यहिंसानस्य सश्चिरे युवाभ्याम् मित्रावरुणो भवमुन्धेयामृचा यद्धक्षये मघोनाम् स्तोत्रेणाम् च स्फूर्धते आनो मित्रसु दीदिभिर्वरुणश्च सधस्था स्वेक्षये मघोनाम् सखीनाम् च वृद्धते
जिमन्नो येषु वरुणक्षत्रम् मृगश्च बिभ्रतः वरुणो राजसातये कृतम् राजेश्वस्तये उच्छन्त्याम् मे यजता देवक्षत्रे ऋषद्गवि श्रुतम् सो मन्नहस्तभिरापद्भिर्धावदन्नराभिभ्रतावत्तनानसम् यश्चिके दश सुक्रतुर्देवत्रा सभ्रवीतुनः वरुणो यस्य दर्शतो मित्रो धावन ते गिराः ताहि श्रेष्ठ वर्चसा राजानादीर्घश्रुत्तमा ता दत्ततीर्था वृधरता वा नाजने जने ता वामियानोपसे पूर्वा उपब्रुभे स च स्वस्वासस्तु चेतुना वाजाङ्गभिप्रधावने मित्रो अम्भोश्चिदा दुरुक्षया जगातुम् वनते मित्रस्य हि प्रदूर्वतः सुमतिरस्ति विधतः वयम् मित्रस्य वसिष्याम सप्रथस्तमे अनेन सस्तोत यः सत्रावरुणशेषसः इमम् मित्रेमम् जनम् जदथः सञ्जनयथः मामघो नः परिख्यतम् वो अस्माकमृषीणाम् गोपीथेन उरुष्यतम् आजीगिता न सुक्रतू देवो वर्तरिषादसा परूनाय ऋतवे सुदेदधीतः प्रयासे महे ताहि क्षत्रमभिःकृतम् सम्यग सूर्या अमासाते अथ व्रते ममानुषाम् स्वा अन्नधायिदर्शतम् मेषे रथानामुर्वीम् गव्यूतिमेषाम् शातहव्यस्य सुष्टुतिम् दधृक् सोमैर्मनामहे अथायिकाव्यायुवम् दक्षस्य भूर्भिरद्भुतः निकेतुनाजनानाम् चिकेथे भूतदक्षसा तदृतम् पृथिवी भ्रश्रवयेष ऋषीणाम् यसानावरम् पृच्छतिक्षरम् जियामभिः आयद्वामि यजक्षसा मित्रभयम् च सूरजाः यजिष्ठे बहुबाह्ये यजते महेश्वराज्ये बलित्थादेव निष्कृतमादित्यायजतम् बृहत् वरुणमित्रार्य मन्वर्षिष्ठम् क्षतमासाथे आयद्योनिम् हिरण्ययम् वरुणमित्रसदधः धर्ताराचरणीनाम् यन्तम् सुम्नम् रीसादसा विश्वे हि विश्ववेदसो वरुणो मित्रो अर्यमा व्रतापदेव सच्चिरेपान्तिमर्त्यम् ऋषः ते हि सत्यारितस्पृशृता वा नो जने जने सुनीता सस्तुदानोऽस्तीदुरचक्रजः को नु वाम् मित्रास्तु तो वरुणो वा तनूनाम् तत्सु वामेष ते मतिरत्रेभ्ययेष ते मतिः प्रवो मित्राय गायत वरुणाय विपागिरा महे क्षत्रावृतम् बृहत् सम्राजाय कृतयो मित्रश्चोभावरुणश्च देवा देवेषु प्रशस्ता दानशक्तम् पार्थिवस्य महोराजो दिव्यस्य महीवाम् क्षत्रम् देवेषु ऋतमृतेन सपन्ते शिरम् दक्षमासाते अद्रुहा देवो वर्धेते वृष्टिद्या वारीत्या पेषस्पति दानुमत्याः गृहन्तम् गर्दमासाते त्रीरोचनावरुणत्रीम् कृतद्योन्त्रीणि मित्रधारयथो रजांसि वावृधानामपदम् क्षत्रियस्यानुव्रतम् रक्षमाणापजुर्यम् शिरावतीर्वरुणधेनवो वाम् मधुमद्भाम् सिन्धवो मित्रदुःख्रे रयस्तस्तर्वृणवादस्तु श्रेणाम् धिषणानाम् रेतोधा विद्युमन्ताः रादर्देवी मदीदिन्दो हवीमि मध्यन्ति नबुदिता सूर्यस्य राजे मित्रावरुणा सर्वता ते लेतोकाजतनयाय संयो या भर्तारारजसोरोचनस्योदादित्या दिव्या पार्थिवस्य
नवादेवा अमृता मीनंत्यव्रतानी मित्रा वरुणा ध्रुवाणी रुरुणा जिध्यस्यवो नूनं वाम वरुण मित्रवंशी वाम सुमतिम तावाम सम्यगद्रह्वानेशमस्यामधाजसे वजन्ते रुद्रास्याम पादं महा रुद्रा वायुभिर्दत्राजेधाम सुत्रात्रा सूर्या मदस्यं तनुभिः मा कस्याद्भुतक्रतूयम् भूजे मा तनुभिः मा शेष सा मा तनसा आनो ग्रन्थम् विषादसा वरुणमित्रबर्हणाः उभेहम् चारु मध्वरम् विश्वस्य हि प्रचेतसा वरुणमित्रराजतः ईशानाभिप्यतम् धियाः उपनसुतमागतम् वरुणमित्रदासुषाः अस्य सोमस्य पीतये आमित्रे वरुणे वयम् गेर्भ्यर्जुगुमो अत्रिवत् निबर्हिषि सततम् सोम पीतये हृदेनस्थो ध्रुवक्षे मा धर्मणा जातयज्जना निबर्हिषि सततम् सोम पीतये मित्रश्च नो वरुणश्च दुषेधाम् यज्ञमिष्टये निबर्हिषि सतताम् सोम पीतये यदद्यस्थः परापति यदर्भावत्यश्विना यद्वा पुरुभूर्भुजा यदन्तरिक्षागतम् इहत्य पुरुभूज वा पुरुदंसांसि बिभ्रता परस्यायाम् यद्धृगो भुवे द्विष्ठ मा भुजे ईर्माण्यद्वपुषेवपुश्चक्रम् रथस्य ये मधुः पर्यन्यानाहूडा युगा मह्नारजांसि दीयतः तदूषु वा मेरा कृतम् विश्वाय द्वामनुष्टवे नाना जाता वरेपसास्ते बन्धुदेयतुः आयद्वाम् सूर्यारथम् तिष्ठद्रघुष्यतम् सदा परीवामरुषावयो घृणावरन्त आतपाः युवो रत्रिश्चिकेतदिनरा सुम्नेन चेतसा घर्मम् यद्वामरेपसंनासत्यास्नाभूरण्यति उग्रो वाङ्कगुहो ययशृण्वेयावेरुसन्तनिः यद्वाम् दंसोऽभिरश्विनात्तन्नरा ववर्तति मध्वभूषु माधूयुवारुद्रासिषक्तिभिद्युषी यत्स मुद्राधिपर्षधः पक्वाः पृक्षोभरन्दवाम् सत्यमिद्वावु अश्विना युवामाहुर्मयो भुवा तायामन्यामहूत मायामन्नामृणयत्तमा इमा ब्रह्मा निवर्धनाश्विभ्याम् सन्तुसन्तमा या दक्षामरथाङ्गिवावोचाम बृहन्नमाः कोष्ठो देवावश्विनाद्यादिवो मनावसु तच्छ्रवसो वृणन्वसु अद्रिर्वामाभिवासति कुहत्यागुगणश्रुता दिवि देवाना सत्या कस्मिन्नायतथो जने को वा नदीनां स च कम्याथकम् गच्छथकमच्छायुञ्जाधेरथम् कस्य ब्रह्माणिरण्यथो वयम् वामुष्मसीष्टये पौरम् चेद्युदप्रुतम् पौर पौरायजिन्वथः यदीङ्गृभीततादये सिंहमिव दृहस्पदे प्रत्यवानाजुर्योमग्रिमत्कन्नमुञ्जसः युवा यदि कृथः पुनरागामृण्वे वध्वा अस्ति हि वामिगस्तोतास्मसीवाम् सन्दृशिश्रिये नो श्रुतम् मागतमवोभिर्वाजिनीवसु को वा मद्यपूरूणामावनेमत्यानाम् को विप्रो विप्रवाहसावो यज्ञैर्वाजिनीवसु आवाम् रथो रथानाम् ज्येष्ठो यात्यश्विना पुरुचिरस्मयस्थिराङ्गोषो मर्त्येष्वा समूषु वाम् मधुयुवास्माकमस्तु जकृतिः
अर्वाचीनाविचेतसा विभिश्येनेव दीयतम् अश्विनायद्धकर्हिदच्छुश्रोजातमिमम्भवम् अश्वीरोषुभाम्भुजः प्रिञ्चन्ति सुभामृताः प्रतिप्रियतमम्रथमृगाणम् वसुवाहनम् स्तोतावामश्विना वृषिस्तोमेन प्रतिभूषतिमाध्वीमवश्रुतङ्गवम् अत्यायादमश्विना दुरो विश्वा अहं सना तस्रा हिरण्यवर्तनी सुषुम्ना सिन्धु वाघसामाध्वीमवश्रुतम् गवम् आ नो रत्नानि बिभ्रतामश्विना गच्छतम् युवम् रुद्रा हिरण्यवर्तनी जुषाणा वाजिनी वसुमाध्वीमवश्रुतम् गवम् सुष्टुभो वामृषण्वसूरथेवाधीत्याहीता उत वाम् कगुः मृगः पृक्षकृणोति वापुषो माध्वीमवश्रुतम् गमम् बोधिन्मानसा रथ्ये शिराः वनश्रुताः विभिच्य वा नमस्विनानि याथो अद्वयाविनम् माध्वीमवश्रुतम् गमम् आवान्न रामनो युजाश्वासकृषितप्सवः वयो वहन्तपीतये सहसुम्नेभिरश्विनामाध्वीमवश्रुतम् गमम् अश्विना वेह गच्छतम् नासत्यामा विवेनतम् तिरश्चिदर्जया परिभक्तिर्जातमदाभ्यामाध्वीमवश्रुतम् गमम् अस्मिन् यज्ञे आदाभ्याजरितारम् शुभस्पति अवश्युमश्विना युवम् गृणन्तमुपभूषथो माध्वीमवश्रुतम् गवम् अभूदुषारुषत्वसुरानिरधायर्व्याः अयो युवाम् मृषण्वसूरथो दस्रावमत्यो माध्वीमवश्रुतम् गवम् आभात्यग्निरुषसामनीकमुद्विप्राणाम् देवया वाचोऽस्तु अर्वाञ्चालोनम् रथ्येहयातम् विवांसमश्विना घर्ममच्छ न संस्कृतम् प्रमेमेतो गमिष्ठान्ति नूनमश्विनो वस्तु देह याभिभित्तेव सा गमिष्ठा प्रत्यवत्यम् दासुषेतम्भविष्ठा उदायातम् सङ्गवे प्रातरह्नो मध्यन्ति न उदिता सूर्यस्य दिवारक्तमवसा सन्तमेन नेतानीम् प्रीतिरश्विना ददान इदम् इवाम् प्रतिविष्ठा नमोक इमे गृहा अश्विनेदम् दूरोणम् आनो दिवो बृहदः पर्वताराभ्यो यादविषमूर्जम् वहन्ता तमस्विनो रवसा नूतने नमजो भुवा सुप्रणीतीगमेव आनो रयम् वहतमोदभीराणाविश्वान्यमृता सौभागानि रातर्यावानाप्रसमाय जध्वम् पुराग्रध्रादररुषः पिबाधः रातर्हि यज्ञमश्विनाः दधाधेर्प्रसम् सन्ति गपजः पूर्वभाजाः रातर्यमश्विनाहिनो जनसायमस्ति देवजादृष्टम् उदानो अस्मद्यजते विजामः पूर्वः पूर्वो यजमानोपनीयान् हिरण्यध्वम् मधुवर्णा घटस्र प्रक्षोभम् नागतो वर्तते वा मनोजमाश्विना वातरम् गायेनादियाथो दूरिदानि विश्वा यो भूयिष्ठम् न सत्याभ्याम् विवेशजनिष्ठम् वित्तोरते विभागे स दोगमस्य पीबरच्छमीभिरणोर्ध्ववासस्तमित्तु दुर्यात् समस्विनो रवसानूतरे नमयो भुवा सुप्रणीतीगमेव आनो रजम् वहतमोद वीराणा विश्वान्यमृता सौभागानि अश्विना वेह गच्छतम् नासत्यामा विवेनतम् हंसावीव पततमासुताङ्कुप अश्विना हरिणावीव गौराविवानुजवसम् हंसावीव पततमासुताङ्कुप
अश्विनावाजिनी वसुजुषेधाम् यज्ञमिष्टये हंसावेव पदतमासुता उप अत्रिर्यद्वामभरोहन् पृथिवी समजोहवीन्नाधमाने वयोषाः सेनस्य दिज्जवसानूतनेनागच्छतमश्विनासन्तमेन विधीहेष्व वनस्पतेजो निःसूष्यञ्चाइव सुतम् मे अश्विनाहवम् सप्तवध्रिञ्च मुञ्चतम् भीता जनाधमानाजर्षजे सप्तवध्रजे माजाभिरश्विना जिवम् वृक्षम् सञ्च विचाजथः यथा वादः पुष्करणीम् समङ्गयति सर्वदाः एवा ते गर्भजे जतु निरैतुदशमास्यः यथा वादो यथा वनम् यथा समुद्रजे जति एवात्मम् दशमास्य सहाभेहि जरायूना दशमासान्त सयानः कुमारो अधिमातरि निरैतो जीवो अक्षतो जीवो जीवन्त्या अधि महेनो अद्यवो धयोषो राजे दिवित्मति यथा जिन्नो अबोधयस्तत्यस्य वसिवाये सुजाते अश्वसूनृते यासु नीथे सौ जद्रथे व्यौच्छो दुहितर्दिवः साभ्युच्छसी यसि सत्यश्रवसि बाह्ये सुजाते अश्वसूनृते सा नो अद्य भरद्वसुर्योच्छादुहितर्दिवः यो व्यौच्छसी यसि सत्यश्रवसि बाह्ये सुजाते अश्वसूनृते अभिये त्वा विभावरिस्तोमैर्गृणन्ति वह्नयः मघैर्माघोनि सुश्रियो धामन्वन्तस्तु रातयस्तु जाते अश्वसूनृते यच्छिद्धिते गणाजिमे क्षतयन्ति मघत्तये परिचिद्वष्टयो दधर्दधातो राधो अक्रजम् सुजाते अश्वसूनृते ऐषुधा वीरवर्जसमुषो मघोनि सूरिषु ये नो राधांस्यक्रजामघमानो अराधयस्याते अश्वसूनृते तेभ्यो द्युम्नम् बृहद्यसमुषो मघोन्यावः ये नो राधांस्यस्यागव्याभजन्तसूरजस्तु जाते अश्वसूनृते उत नो गोमतीरिष आवाहातुहितर्दिवः साकम् सूर्यस्य रश्मिभिः शुक्लैः सोचद्भिरर्चिभिः सुजाते अश्वसूनृते योच्छादुहितर्दिवो मा चिरन्तनुथा अपाह नेत्वास्तेनम् यथा रिपुम् तपादिसूरो अर्चिषा सुजाते अश्वसूनृते एतावद्वेदूषस्त्वम् भूयो बाधातु मर्हसि या स्तोतृभ्यो विभावर्युच्छन्ति न प्रमीयसे सुजाते अश्वसूनृते युदध्यामानम् बृहति मृतेन ऋतावरीमरुणप्सम् विभाति देवीमुषसं स्वरावहन्तीम् प्रतिविप्रासो मतिभिर्जरन्ते येषा जनम् दर्शता बोधयन्ति युगान्वसक्रम्भतीयात्यग्रे जगद्रथा बृहति विश्वमिन्मोषा ज्योतिर्यच्छत्यग्रे अह्ना येषा गोभीररुणेभिर्युजानाश्रेधन्ति रयुमप्रायुचक्रे पथोरदन्ति सुविताय देवी पोरुष्टुता विश्वभारा विभाति येडाव्ये नीभवति द्विपर्घाविष्कृण्वाना तन्वम् पुरस्ताद् ऋतस्य मन्थामन्वेति साधु प्रजानति वनति सोऽभिनादि येषा शुभ्रालतन्वो विधानोऽद्वेव स्वादि द्विषयेनो अस्थाद् अपद्वेषो बाधमानातमाम् शुषा युवो दुहिता ज्योतिषाघात् येषा प्रदीचीदुहिता जिवोन्रेण्योषेव भद्रादिनीते अप्साः ज्योन्वदेदासुषेवार्यानि पुनर्ज्योतिर्युवतिः पूर्वथाकः
युञ्जते मन उत युञ्जते धियो भित्प्रभित्प्रस्य बृहतो विपश्चिताः विहोत्रादेवयुना विजेगयिन्मही देवस्य सविदुः परुष्टुतिः विश्वारूपाणि प्रतिपुञ्जते कविः प्रासावीद्भद्रम् द्युपदे चतुष्पदे इनागमख्यत्सविदावरेण्यो न प्रजानपुषसो विराजति यस्य प्रजानमन्वन्ययज्ञयद्देवा देवस्य महिमानमोजसा यः पार्थिवानि विमे सजेत सोरजांसि देवस्य विदामहि त्वरा उदयासि समिदस्त्रीणि रोचनोद सूर्यस्य रश्मिभिः समुच्छसि उतरात्रीमुभयदः परीयस उत मित्रो भवसि देवधर्माभिः उदेशीषे प्रसवस्य त्वमेकयिदुत पूजा भवसि देवजामभिः उदेदम् विश्वम्भुवनम् विराजसि स्यावास्वस्ते सविदस्तो मानसे तत्स विदुर्वृणीमहे वयम् देवस्य भोजनम् श्रेष्ठम् सर्वधातमम् तु रम्भकस्य धीमहि अस्य हि स्वयासस्तरम् स विदुः कश्चन प्रियम् न मिनन्ति स्वराज्यम् स हि रत्नानि दाजुषे सुभाति सविता भगाः तम् भागम् चित्रमीमहे अद्यानो देवसविदः प्रजावत्साभिः सौभागम् परा दुष्वप्यम् सुव विश्वानि देवसविदर्दुरितानि परा सुव यद्भद्रम् तन्नासुव अनागसो अदीतये देवस्य सवितुस्सवे विश्वा वामानि धीमहि आविश्वदेवम् सत्पादिम् सूक्तैरद्या वृणीमहे सत्यसवम् सवितारम् यजिवे बुभे अहनि पुनयेद्य प्रायच्छन् स्वाधीर्देवस्य पिता यजिमा विश्वा जातान्या श्रावयति श्लोकेन न च स्वाधी स पिता अच्छा वद तव सङ्गेभिराभिस्त्वहि पर्जन्यम् नमसा विवास कणिक्रदृढभो जीरदा नूरेतो दधात्योषधीषु गर्भम् वृक्षान् हन्ति दहन्ति रक्षसो विश्वम् विभाज भुवनम् महावधात् उतानागायीषते वृष्ण्यावतो यत्पर्जन्यस्तनजह्नन्ति दुष्कृताः रथीमकषया स्वाङ्गभिक्षिपन्नाविर्दूतान् क्रीडुते वर्ष्या आह दूरात् सिंहस्य स्तनथा उदीरते यत्पर्जन्यः कृणुते वर्ष्या अन्नभाः प्रवाता वान्ति पतयम् विद्युत उदोषधीर्जिहते पिन्वते स्वाहा इरा विश्वस्मै भुवनाय जायते यत्पर्जन्यः पृथिवीम् रेतसावति यस्य व्रते पृथिवीरम् नामीति यस्य व्रते स भवज्जर्भूरीति यस्य व्रतमोषधीर्विश्वरूपाः सनः पर्जन्यमहि शर्म यच्छ जिवो नो वृष्टिम् मारुतोररीध्वम् प्रबिन्वद वृष्णो अश्वस्य धाराः अर्वामेतेन स्तनयिद्रमे ह्यपोनिषिञ्जन्न सूरः पिधानाः अभिक्रन्दस्तनयगर्भमाधा उदन्वता परीधीयारथेन त्रिधिम् सुकर्षविषीतन्यञ्चम् समाभवन्तोद्वतो निपादाः महान्तम् को समुदतारिषिञ्जस्यन्तन्ताम् तुल्या विषीताः पुरस्तात् घृते नद्या वा पृथिवीव्युन्धि सुप्रपाणम् भवत्वग्भ्याभ्याः यत्पर्जन्यकनिक्रदस्तनजह्नंसि दुष्कृताः प्रतीदम् विश्वम् मोदते यत्किञ्च पृथिव्यामधि अवर्णीर्वर्णमुदुषु गृभाजा गर्धन् वाण्यत्येतवाहु
अजीजनवोषधीर्भोजनायकमुदप्रजाभ्यो विदो मनीषाम् गलिच्छापर्वतानाम् क्षिद्रम् बिभर्ति पृथिवी प्रजाभूमिम् प्रवत्वति मह्ना जनोषी महि सोमासस्त्वा विचारिणी प्रतिष्ठो भञ्जक्तुभिः प्रजा वाजन्महेषन्तम् वेरुमस्य अर्जुनि दृढादिर्यावनस्पतीर्ध्वशार्धस्योजसा यत्ते अभ्रस्य विद्युतो दिवो वर्षन्ति वृष्टयः वर्षन्तु ते विभावरि दिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जिः सम्राजे बृहदच्चागभीरम् ब्रह्मप्रियम् वरूणाय श्रुताय वियो जघान समिते वधर्मोपस्थिरे पृथिवीम् सूर्याय वनेषुव्या अन्तरिक्षम् तथा नवाजमर्वत्सुभय उस्र्यासु सत्सुक्रतम् वरो नो अत्स्वा अग्निम् दिवि सूर्यमदधात्सोमद्रौः नीचेन भारम् वरो नः कबन्धम् प्रसादर्जरोदासी अन्तरिक्षम् तेन विश्वस्य भुवनस्य राजाय वन्नवृष्टिर्व्योनत्तिभूम उनत्तिभूमिम् पृथिवीमुदद्याम् यदा दुग्धम् वरो नो वह्यादित् समभ्रेण वसतपर्वदासस्तविषीयन्तः श्रदयन्त वीराः इमामूर्ष्वा सुरस्य श्रुतस्य महीम् मायाम् वरुणस्य प्रवोचम् मानेनेव तस्थिवाम् अन्तरिक्षे वियो ममे पृथिवीम् सूर्येण इमामूलकवितपस्य मायाम् महीम् देवस्य न किरातधर्ष एकम् यदुद्राण प्रणन्देनीरा सिञ्चन्तीरवनयः समुद्रम् हर्यम् यम् वरुणमित्रियम् वासखायम् वासदमिद्भ्रातरम् वा वेशम् वा नित्यम् वरुणारणम् वा यत्सीमा कश्च घृणासिश्रथस्तत् हितवासो यद्रीर्वर्ण जीवियैर्वाघा सत्यमुदयन्न विद्म सर्वाता विश्वसिधिरेव देवाधाते श्याम वरुणप्रियासाः इन्द्राग्नेयमवस उभावाजेषु मर्त्यम् दृढाजित्सप्रभेदधिद्युम्ना वाणीरिव त्रितः जापृतरासु दुष्टराजा वाजेषु श्रवाय्या या पञ्चदर्षणीरवीन्द्राग्नीताः वामहे तयोरिदमवत्सवस्निग्मादिग्जन्मघो नोः प्रतिदृढागमश्चर्गवाम्रत्रघ्नजेषते वामेषेरथानामिन्द्राग्निः वामहे पतीतुरस्य राधसो विद्वांसा गिर्वाणस्तमा तादृहन्तामनुज्योन्मर्ताय देवापदभा अर्हन्ताचित्पुरोदधेम् देव देवा वर्वते येन्द्रादिभ्या महाविभव्यम् सोष्यम् घृतान्नभूतमद्रीभिः तादूरिषुश्रवो बृहद्रयम् गृणत्सो दिधृतमिषम् गृणत्सो दिधृतम् प्रवो महे मतयो यन्तविष्णवे मरुत्वादे गिरिजाये वजामारुत् प्रसर्धाय प्रयज्यवे सुखादये तमसे भन्दजिष्टये धुनिम् व्रताय समसे प्रये जातामहिनाय च नु स्वयम् प्रविद्मा बृहदये भजामारुत् कृत्वा तद्वो मरुतो नाशिषेदो दानामह्नादेशावसिष्टा सोनाद्रयः प्रजे ृगदशृण्भिरे गिरा सुभ्राये भजामारुत् न येषामिरी सशस्तयेष्टानयो न स्वविद्युतः प्रस्पन्द्रासोऽधुनीनाम् स चक्रमेव हतो विरोधुक्रमस्य मानस्मात् सदसये भजामारुत्
यदायुद्धत्मना स्वादधिष्णुभिर्विष्पर्धसो विमाहसो जिगादिसे वृधो नृधि स्वनो नवो मेदयद्विषात्येषो जिस्त विषये भयामरुत् येना सकन्दरिञ्जस्वतो जिडस्थारस्मानो हिरण्यया स्वायुधा स युष्मिनाः अपारो वो महिमा वृद्धतमसस्त्वेषम् सवो वत्ते भजामरुत् स्थादारोगि प्रसीदो मन्त्रिशिस्तनतेन पुरुष्यता विदस्सु सुक्वां सोनाग्नजाः ते रुद्राधस्सुमघाग्नयो यथा विद्युम्ना आवन्त्वे भजामरुत् दीर्घम् ऋतुपप्रदे सद्मपार्थिवम् ज्येषामज्वेष्वामः सर्धाम् सद्भूतैरताम् अधेषो नो मरुतो गातुमेत न श्रोताहम् जरुद्रे भजामरुत् विष्णोर्मः स मन्यभोजिजोतनस्मद्रथ्यो न पद्मेडान्ति सरुतः नन्दानो यज्ञम् यज्ञया सुसविश्रोताहव परक्षये भजामरुत् ज्येष्ठा सोनपर्वदासो व्यो मनियूयन्तस्य प्रचेतसस्याद दुर्धर्दवो निरः हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो मावः ताम् मावः जातवेदो लक्ष्मीमलभगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषाणाम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवी अर्जुषता काम् सोऽस्मिताम् हिरण्यप्राकारमाद्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिवोपह्वये श्रियम् चन्द्राम् प्रभाताम् यशसा ज्वलन्तीम् श्रियम् लोके देवदृष्टामुदाराम् ताम् पद्मिनीभिम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुसन्तु मायान्तराजाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसकीर्तिश्चमिलासः प्रादर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे क्षुद्विपासाबलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसवृद्धिम् च सर्वान्निर्नुत मे गृहात् गन्धद्वाराम् दुराधरणाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् ताभिहो बह्वजे श्रियम् मनसः काममागूरिम् वाचः सत्यमसीमहि वसूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् वाचय मे कुले मातरम् पद्ममालिनीम् आपसृजन्तः स्निग्धानि चिक्रीतपस मे गृहे निज देवीम् मातरम् श्रियम् वाचय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् क्षेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो मावः आर्द्राम् जःकरणीम् जष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो मावः ताम् मावः जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्यो स्वान् विन्देयम् पुरुषानहम् यस्तु च प्रयतो भूत्वा जुहुयादाज्यमन्वाहम् सूक्तम् पञ्चदशर्चम् च श्रीकामः सततम् जपे पद्मानने पद्मभूरो पद्माक्षी पद्मसम्भवे तन्मे भजति पद्माक्षी येन सौख्यम् लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने
धनम् मे कृताम् देवि सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायदाक्षि विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मम् मयि सन्निधत्स्व पुत्रपौत्रधनम् धान्यम् हस्य स्वाहा जगवेरथम् प्रजानाम् भवति माता आयुष्पन्दम् करोतु मे धनवग्निर्धनम् वायुर्धनम् सूर्योधनमवसुः धनमिन्द्रो बृहस्पतिर्वरुणम् धनमश्रुते वैरतेजसोमम् विभ सोमम् विपदु वृत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिनः न क्रोधो न जमात्सर्यम् न लोभो नाशुभावातिः भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत् सरसिजनिलये सरोजहस्ते धवलधराम् सुखगन्धमाल्यशोभे भगवजिगरिवल्लभे मनोज्ञे त्रिभुवनभूजिगरिप्रसीद मह्यम् विष्णुपत्नीम् क्षमाम् देवीम् माधवीम् माधवप्रियाम् लक्ष्मीम् प्रियसखीम् देवीम् नमाम्यच्युतवल्लभाम् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्महालक्ष्मी प्रचोदयात् श्रीवर्वर्चस्वमायुष्यमारोग्यमाभिधाच्छोभमानम् महीयते धान्यम् धनमवशम् बहुत्र लाभम् सदसम् वत्सरम् दीर्घमायुः विश्वेश्वराय नमः ॐ ह्यग्ने प्रथमो बलोदास्य धियो अभवोदस्महोदा त्वम् धीम् मृगन्नगणाद्दुष्टरेदुसः विश्वस्तैसः शेषहध्यै अधाहो धान्यसि ज्योतिषयनिरस्वदिषयन्नेभ्यः सन् तम् वानरः प्रथमम् देवयन्तो बहो राजे चितयन्तो अनुग्मन् प्रदेवयन्तम् बहुभिर्वसव्यै स्वेरयम् जाग्रुवाम् सो अनुग्मन् सन्तमग्निम् दर्शनम् बृहन्तम् पपावन्तम् विश्वहादिवांसम् पदम् देवस्य नमसाव्यन्तश्रवश्रवश्रव आपन्नमृक्तम् नामानि चिद्धतिरे यज्ञियानि भद्रायान्तेर्णयम् दसन्दृष्टौ त्वाम् वर्धम् दक्षिणयः पृथिव्याम् त्वाम् राय उभया सोजनानाम् त्वम् कालादरणे चेत्यो भो पिया मादा सदमिन्मानुषाणाम् स प्रियो विक्ष्वा अग्निर्होता मन्त्रो निषसाधादीयान् तन्वा भयन्तमादीदिवाम् समुपज्ञपाधो नमसा सदेम तन्त्वा भयम् शुद्ध्यो होनव्यामग्ने संनायवायीमहे दे भयन्ताः त्वम् विशो अनयो दीद्या नो दिवो अग्ने बृहतारोचरेण विशाम् कविम् विश्वतिम् सस्वदीनाम् निदोषनम् ऋषभम् च ऋषणीनाम् रेदीषणि विषयम् तम् पावकम् राजन्तमग्निम् च जतम् राजीनाम् सो अग्नयी चेत् समेतमत्तो यस्तारत्सविधा हव्यदातिम् य आहो जिम्बरिवेदा नमोऽभिर्विश्वे स वामादधे त्वोदाः अस्माभूदेव हि महे विधेम नमोऽभिरग्ने समिधोदहव्यैः वेदीषु नो सहसो गीर्भिरुक्तैराते भद्रायाम् सुमतो यतेम आयस्तथन्तरोदासी विभासाश्रवोऽभिश्च श्रभस्याहस्तरुद्रः बृहद्भिर्वाजैस्तवीरेभिरस्ते रेमद्धीरग्नेवितरम् विभाहि नृपद्वसो सदमिद्धे ह्यस्ते भूरि तोकायतनयाय पश्वः पूर्वीरिणो बृहतीरारे अघ अस्मे भद्रासौ श्रवसानि सन्तु
पुरोण्यग्ने पुरुधा त्वाजा वसूरिराजन् वसुता देहस्याम् पुरोणिहित्वे पूर्वारसञ्जग्ने वसु विधते राजभित्वे भद्रं नो अभिवादयमनाः